च नमः कुल्याय च सरस्वताय च नमो नदनाय च व्यवसाय च नमः गुप्ताय च नमो विघ्नाय च वत्याय च नमो मेजाय च विद्युताय च नमो वर्धाय च नमो वत्याय च रम्याय च नमो वत्याय च वसुपते च नमः गन्नर नमः सिंहवे पशुपते च नमः उग्राय च नमः भीमाय च नमो ग्रीविधाय च द्विविधाय च नमो हन्ते च अन्यसे च नमो वृषेभ्यो हरिकेशभ्यो नमस्तराय च नमः संभवाय च मनोभवाय च नमः शंकराय च महेश्वराय च नमः सर्वाय च शिवतराय च नमः प्रभाय च प्रजाय च नमः प्रणताय च चोत्रणाय च नमस्ताय च कुल्याय च नमः सक्ताय च भिन्नाय च नमः श्रीकृत्याय च प्रभाय च नमः चिलाय च कन्याय च कर्वदिने कुलसे च नमः धीर्याय च कंधाय च नमो व्रजाय च कुष्ठाय च नमत्याय च वयाय च नमो हृदाय च निपिताय च नमः कषाय च कन्मषाय च नमः सुखाय च हरिताय च नमः सर्वधराय च नमः नमो पुनाय च तृणदसाय च नमो उद्गमाय च जलघटे च नमः अखिलते च प्रखिलते च नमः जेभ्यो धनुष्वाय च नमो